अथ श्रीपश्चिमाभिमुख मखस्थलहनूमदष्टकम्। विद्याबलसमायुक्तमञ्जना वायुनन्दनम् मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। रविरक्षापरं भावि परमेष्ठिनमव्ययम् मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। सुग्रीवमित्रं सुग्रीवमुखबाहूरुपादकम् मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। श्रीराघवसरोजाङ्घ्रिभृङ्गं लङ्घितसागरम् मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। मैनाकाश्लिष्टमक्लेशं जितकद्रुं महाबलम् मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। सिंहिकाहिंसकं शङ्कुलङ्किणी बलभञ्जकम् मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। लङ्कासैन्याक्षफालाक्षमिन्द्रजिद्बलभञ्जकम् मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। अशोकवनिताशोकशोषकं रामसेवकम् मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। सत्यात्मतीर्थशिष्येण वादिराजेन निर्मितम् हनूमदष्टकं नित्यं पठेद्यः सिद्धिमाप्नुयात्। जाम्बवत्पूज्यपादाब्जं वरुणाशाविराजितम् हनूमन्तं सदा वन्दे रामसेवकमादरात्। इति श्रीमखस्थलहनूमदष्टकम्। अथ श्रीपश्चिमाभिमुख मखस्थलहनूमदष्टकम्। विद्याबलसमायुक्तमञ्जना वायुनन्दनम् मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। रविरक्षापरं भावि परमेष्ठिनमव्ययम् मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। सुग्रीवमित्रं सुग्रीवमुखबाहूरुपादकम् मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। श्रीराघवसरोजाङ्घ्रिभृङ्गं लङ्घितसागरम् मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। मैनाकाश्लिष्टमक्लेशं जितकद्रुं महाबलम् मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। सिंहिकाहिंसकं शङ्कुलङ्किणी बलभञ्जकम् मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। लङ्कासैन्याक्षफालाक्षमिन्द्रजिद्बलभञ्जकम् मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। अशोकवनिताशोकशोषकं रामसेवकम् मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। सत्यात्मतीर्थशिष्येण वादिराजेन निर्मितम् हनूमदष्टकं नित्यं पठेद्यः सिद्धिमाप्नुयात्। जाम्बवत्पूज्यपादाब्जं वरुणाशाविराजितम् हनूमन्तं सदा वन्दे रामसेवकमादरात्। इति श्रीमखस्थलहनूमदष्टकम्। अथ श्रीपश्चिमाभिमुख मखस्थलहनूमदष्टकम्। विद्याबलसमायुक्तमञ्जना वायुनन्दनम् मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। रविरक्षापरं भावि परमेष्ठिनमव्ययम् मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। सुग्रीवमित्रं सुग्रीवमुखबाहूरुपादकम् मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। श्रीराघवसरोजाङ्घ्रिभृङ्गं लङ्घितसागरम्। मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। मैनाकाश्लिष्टमक्लेशं जितकद्रुं महाबलम्। मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। सिंहिकाहिंसकं शङ्कुलङ्किणी बलभञ्जकम्। मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। लङ्कासैन्याक्षफालाक्षमिन्द्रजिद्बलभञ्जकम्। मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। अशोकवनिताशोकशोषकं रामसेवकम्। मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। सत्यात्मतीर्थशिष्येण वादिराजेन निर्मितम्। हनूमदष्टकं नित्यं पठेद्यः सिद्धिमाप्नुयात्। जाम्बवत्पूज्यपादाब्जं वरुणाशाविराजितम्। हनूमन्तं सदा वन्दे रामसेवकमादरात्। इति श्रीमखस्थलहनूमदष्टकम्। अथ श्रीपश्चिमाभिमुख मखस्थलहनूमदष्टकम्। विद्याबलसमायुक्तमञ्जना वायुनन्दनम्। मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। रविरक्षापरं भावि परमेष्ठिनमव्ययम्। मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। सुग्रीवमित्रं सुग्रीवमुखबाहूरुपादकम्। मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। श्रीराघवसरोजाङ्घ्रिभृङ्गं लङ्घितसागरम्। मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। मैनाकाश्लिष्टमक्लेशं जितकद्रुं महाबलम्। मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। सिंहिकाहिंसकं शङ्कुलङ्किणी बलभञ्जकम्। मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। लङ्कासैन्याक्षफालाक्षमिन्द्रजिद्बलभञ्जकम्। मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। अशोकवनिताशोकशोषकं रामसेवकम्। मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। सत्यात्मतीर्थशिष्येण वादिराजेन निर्मितम्। हनूमदष्टकं नित्यं पठेद्यः सिद्धिमाप्नुयात्। जाम्बवत्पूज्यपादाब्जं वरुणाशाविराजितम्। हनूमन्तं सदा वन्दे रामसेवकमादरात्। इति श्रीमखस्थलहनूमदष्टकम्। अथ श्रीपश्चिमाभिमुख मखस्थलहनूमदष्टकम्। विद्याबलसमायुक्तमञ्जना वायुनन्दनम्। मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। रविरक्षापरं भावि परमेष्ठिनमव्ययम्। मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। सुग्रीवमित्रं सुग्रीवमुखबाहूरुपादकम्। मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। श्रीराघवसरोजाङ्घ्रिभृङ्गं लङ्घितसागरम्। मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। मैनाकाश्लिष्टमक्लेशं जितकद्रुं महाबलम्। मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। सिंहिकाहिंसकं शङ्कुलङ्किणी बलभञ्जकम्। मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। लङ्कासैन्याक्षफालाक्षमिन्द्रजिद्बलभञ्जकम्। मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। अशोकवनिताशोकशोषकं रामसेवकम् मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। सत्यात्मतीर्थशिष्येण वादिराजेन निर्मितम् हनूमदष्टकं नित्यं पठेद्यः सिद्धिमाप्नुयात्। जाम्बवत्पूज्यपादाब्जं वरुणाशाविराजितम् हनूमन्तं सदा वन्दे रामसेवकमादरात्। इति श्रीमखस्थलहनूमदष्टकम्। अथ श्रीपश्चिमाभिमुख मखस्थलहनूमदष्टकम्। विद्याबलसमायुक्तमञ्जना वायुनन्दनम् मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। रविरक्षापरं भावि परमेष्ठिनमव्ययम् मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। सुग्रीवमित्रं सुग्रीवमुखबाहूरुपादकम् मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। श्रीराघवसरोजाङ्घ्रिभृङ्गं लङ्घितसागरम् मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। मैनाकाश्लिष्टमक्लेशं जितकद्रुं महाबलम् मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। सिंहिकाहिंसकं शङ्कुलङ्किणी बलभञ्जकम् मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। लङ्कासैन्याक्षफालाक्षमिन्द्रजिद्बलभञ्जकम् मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। अशोकवनिताशोकशोषकं रामसेवकम् मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। सत्यात्मतीर्थशिष्येण वादिराजेन निर्मितम् हनूमदष्टकं नित्यं पठेद्यः सिद्धिमाप्नुयात्। जाम्बवत्पूज्यपादाब्जं वरुणाशाविराजितम् हनूमन्तं सदा वन्दे रामसेवकमादरात्। इति श्रीमखस्थलहनूमदष्टकम्। अथ श्रीपश्चिमाभिमुख मखस्थलहनूमदष्टकम्। विद्याबलसमायुक्तमञ्जना वायुनन्दनम् मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। रविरक्षापरं भावि परमेष्ठिनमव्ययम् मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। सुग्रीवमित्रं सुग्रीवमुखबाहूरुपादकम् मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। श्रीराघवसरोजाङ्घ्रिभृङ्गं लङ्घितसागरम् मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। मैनाकाश्लिष्टमक्लेशं जितकद्रुं महाबलम् मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। सिंहिकाहिंसकं शङ्कुलङ्किणी बलभञ्जकम् मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। लङ्कासैन्याक्षफालाक्षमिन्द्रजिद्बलभञ्जकम् मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। अशोकवनिताशोकशोषकं रामसेवकम् मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। सत्यात्मतीर्थशिष्येण वादिराजेन निर्मितम् हनूमदष्टकं नित्यं पठेद्यः सिद्धिमाप्नुयात्। जाम्बवत्पूज्यपादाब्जं वरुणाशाविराजितम् हनूमन्तं सदा वन्दे रामसेवकमादरात्। इति। श्रीमखस्थलहनूमदष्टकम्। अथ श्रीपश्चिमाभिमुख मखस्थलहनूमदष्टकम्। विद्याबलसमायुक्तमञ्जना वायुनन्दनम् मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। रविरक्षापरं भावि परमेष्ठिनमव्ययम् मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। सुग्रीवमित्रं सुग्रीवमुखबाहूरुपादकम् मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। श्रीराघवसरोजाङ्घ्रिभृङ्गं लङ्घितसागरम् मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। मैनाकाश्लिष्टमक्लेशं जितकद्रुं महाबलम् मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। सिंहिकाहिंसकं शङ्कुलङ्किणी बलभञ्जकम् मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। लङ्कासैन्याक्षफालाक्षमिन्द्रजिद्बलभञ्जकम् मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। अशोकवनिताशोकशोषकं रामसेवकम् मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। सत्यात्मतीर्थशिष्येण वादिराजेन निर्मितम् हनूमदष्टकं नित्यं पठेद्यः सिद्धिमाप्नुयात्। जाम्बवत्पूज्यपादाब्जं वरुणाशाविराजितम् हनूमन्तं सदा वन्दे रामसेवकमादरात्। इति श्रीमखस्थलहनूमदष्टकम्। अथ श्रीपश्चिमाभिमुख मखस्थलहनूमदष्टकम्। विद्याबलसमायुक्तमञ्जना वायुनन्दनम् मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। रविरक्षापरं भावि परमेष्ठिनमव्ययम् मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। सुग्रीवमित्रं सुग्रीवमुखबाहूरुपादकम् मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। श्रीराघवसरोजाङ्घ्रिभृङ्गं लङ्घितसागरम् मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। मैनाकाश्लिष्टमक्लेशं जितकद्रुं महाबलम् मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। सिंहिकाहिंसकं शङ्कुलङ्किणी बलभञ्जकम् मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। लङ्कासैन्याक्षफालाक्षमिन्द्रजिद्बलभञ्जकम् मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। अशोकवनिताशोकशोषकं रामसेवकम् मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। सत्यात्मतीर्थशिष्येण वादिराजेन निर्मितम् हनूमदष्टकं नित्यं पठेद्यः सिद्धिमाप्नुयात्। जाम्बवत्पूज्यपादाब्जं वरुणाशाविराजितम् हनूमन्तं सदा वन्दे रामसेवकमादरात्। इति श्रीमखस्थलहनूमदष्टकम्। अथ श्रीपश्चिमाभिमुख मखस्थलहनूमदष्टकम्। विद्याबलसमायुक्तमञ्जना वायुनन्दनम् मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। रविरक्षापरं भावि परमेष्ठिनमव्ययम् मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। सुग्रीवमित्रं सुग्रीवमुखबाहूरुपादकम्। मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। श्रीराघवसरोजाङ्घ्रिभृङ्गं लङ्घितसागरम्। मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। मैनाकाश्लिष्टमक्लेशं जितकद्रुं महाबलम्। मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। सिंहिकाहिंसकं शङ्कुलङ्किणी बलभञ्जकम्। मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। लङ्कासैन्याक्षफालाक्षमिन्द्रजिद्बलभञ्जकम्। मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। अशोकवनिताशोकशोषकं रामसेवकम्। मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। सत्यात्मतीर्थशिष्येण वादिराजेन निर्मितम्। हनूमदष्टकं नित्यं पठेद्यः सिद्धिमाप्नुयात्। जाम्बवत्पूज्यपादाब्जं वरुणाशाविराजितम्। हनूमन्तं सदा वन्दे रामसेवकमादरात्। इति श्रीमखस्थलहनूमदष्टकम्। अथ श्रीपश्चिमाभिमुख मखस्थलहनूमदष्टकम्। विद्याबलसमायुक्तमञ्जनावायुनन्दनम्। मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। रविरक्षापरं भावि परमेष्ठिनमव्ययम्। मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। सुग्रीवमित्रं सुग्रीवमुखबाहूरुपादकम्। मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। श्रीराघवसरोजाङ्घ्रिभृङ्गं लङ्घितसागरम्। मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। मैनाकाश्लिष्टमक्लेशं जितकद्रुं महाबलम्। मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। सिंहिकाहिंसकं शङ्कुलङ्किणी बलभञ्जकम्। मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। लङ्कासैन्याक्षफालाक्षमिन्द्रजिद्बलभञ्जकम्। मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। अशोकवनिताशोकशोषकं रामसेवकम्। मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। सत्यात्मतीर्थशिष्येण वादिराजेन निर्मितम्। हनूमदष्टकं नित्यं पठेद्यः सिद्धिमाप्नुयात्। जाम्बवत्पूज्यपादाब्जं वरुणाशाविराजितम्। हनूमन्तं सदा वन्दे रामसेवकमादरात्। इति श्रीमखस्थलहनूमदष्टकम्। अथ श्रीपश्चिमाभिमुख मखस्थलहनूमदष्टकम्। विद्याबलसमायुक्तमञ्जनावायुनन्दनम्। मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। रविरक्षापरं भावि परमेष्ठिनमव्ययम्। मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। सुग्रीवमित्रं सुग्रीवमुखबाहूरुपादकम्। मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। श्रीराघवसरोजाङ्घ्रिभृङ्गं लङ्घितसागरम्। मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। मैनाकाश्लिष्टमक्लेशं जितकद्रुं महाबलम्। मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। सिंहिकाहिंसकं शङ्कुलङ्किणी बलभञ्जकम्। मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। लङ्कासैन्याक्षफालाक्षमिन्द्रजिद्बलभञ्जकम्। मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। अशोकवनिताशोकशोषकं रामसेवकम्। मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। सत्यात्मतीर्थशिष्येण वादिराजेन निर्मितम्। हनूमदष्टकं नित्यं पठेद्यः सिद्धिमाप्नुयात्। जाम्बवत्पूज्यपादाब्जं वरुणाशाविराजितम्। हनूमन्तं सदा वन्दे रामसेवकमादरात्। इति श्रीमखस्थलहनूमदष्टकम्। अथ श्रीपश्चिमाभिमुख मखस्थलहनूमदष्टकम्। विद्याबलसमायुक्तमञ्जनावायुनन्दनम्। मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। रविरक्षापरं भावि परमेष्ठिनमव्ययम्। मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। सुग्रीवमित्रं सुग्रीवमुखबाहूरुपादकम्। मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। श्रीराघवसरोजाङ्घ्रिभृङ्गं लङ्घितसागरम्। मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। मैनाकाश्लिष्टमक्लेशं जितकद्रुं महाबलम्। मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। सिंहिकाहिंसकं शङ्कुलङ्किणी बलभञ्जकम्। मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। लङ्कासैन्याक्षफालाक्षमिन्द्रजिद्बलभञ्जकम्। मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। अशोकवनिताशोकशोषकं रामसेवकम्। मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। सत्यात्मतीर्थशिष्येण वादिराजेन निर्मितम्। हनूमदष्टकं नित्यं पठेद्यः सिद्धिमाप्नुयात्। जाम्बवत्पूज्यपादाब्जं वरुणाशाविराजितम्। हनूमन्तं सदा वन्दे रामसेवकमादरात्। इति श्रीमखस्थलहनूमदष्टकम्। अथ श्रीपश्चिमाभिमुख मखस्थलहनूमदष्टकम्। विद्याबलसमायुक्तमञ्जनावायुनन्दनम्। मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। रविरक्षापरं भावि परमेष्ठिनमव्ययम्। मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। सुग्रीवमित्रं सुग्रीवमुखबाहूरुपादकम्। मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। श्रीराघवसरोजाङ्घ्रिभृङ्गं लङ्घितसागरम्। मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। मैनाकाश्लिष्टमक्लेशं जितकद्रुं महाबलम्। मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। सिंहिकाहिंसकं शङ्कुलङ्किणी बलभञ्जकम्। मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। लङ्कासैन्याक्षफालाक्षमिन्द्रजिद्बलभञ्जकम्। मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। अशोकवनिताशोकशोषकं रामसेवकम्। मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। सत्यात्मतीर्थशिष्येण वादिराजेन निर्मितम्। हनूमदष्टकं नित्यं पठेद्यः सिद्धिमाप्नुयात्। जाम्बवत्पूज्यपादाब्जं वरुणाशाविराजितम्। हनूमन्तं सदा वन्दे रामसेवकमादरात्। इति श्रीमखस्थलहनूमदष्टकम्। अथ श्रीपश्चिमाभिमुख मखस्थलहनूमदष्टकम्। विद्याबलसमायुक्तमञ्जना वायुनन्दनम् मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। रविरक्षापरं भावि परमेष्ठिनमव्ययम् मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। सुग्रीवमित्रं सुग्रीवमुखबाहूरुपादकम् मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। श्रीराघवसरोजाङ्घ्रिभृङ्गं लङ्घितसागरम् मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। मैनाकाश्लिष्टमक्लेशं जितकद्रुं महाबलम् मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। सिंहिकाहिंसकं शङ्कुलङ्किणी बलभञ्जकम् मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। लङ्कासैन्याक्षफालाक्षमिन्द्रजिद्बलभञ्जकम् मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। अशोकवनिताशोकशोषकं रामसेवकम् मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। सत्यात्मतीर्थशिष्येण वादिराजेन निर्मितम् हनूमदष्टकं नित्यं पठेद्यः सिद्धिमाप्नुयात्। जाम्बवत्पूज्यपादाब्जं वरुणाशाविराजितम् हनूमन्तं सदा वन्दे रामसेवकमादरात्। इति श्रीमखस्थलहनूमदष्टकम्। अथ श्रीपश्चिमाभिमुख मखस्थलहनूमदष्टकम्। विद्याबलसमायुक्तमञ्जना वायुनन्दनम् मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। रविरक्षापरं भावि परमेष्ठिनमव्ययम् मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। सुग्रीवमित्रं सुग्रीवमुखबाहूरुपादकम् मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। श्रीराघवसरोजाङ्घ्रिभृङ्गं लङ्घितसागरम् मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। मैनाकाश्लिष्टमक्लेशं जितकद्रुं महाबलम् मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। सिंहिकाहिंसकं शङ्कुलङ्किणी बलभञ्जकम् मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। लङ्कासैन्याक्षफालाक्षमिन्द्रजिद्बलभञ्जकम् मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। अशोकवनिताशोकशोषकं रामसेवकम् मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। सत्यात्मतीर्थशिष्येण वादिराजेन निर्मितम् हनूमदष्टकं नित्यं पठेद्यः सिद्धिमाप्नुयात्। जाम्बवत्पूज्यपादाब्जं वरुणाशाविराजितम् हनूमन्तं सदा वन्दे रामसेवकमादरात्। इति श्रीमखस्थलहनूमदष्टकम्। अथ श्रीपश्चिमाभिमुख मखस्थलहनूमदष्टकम्। विद्याबलसमायुक्तमञ्जना वायुनन्दनम् मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। रविरक्षापरं भावि परमेष्ठिनमव्ययम् मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। सुग्रीवमित्रं सुग्रीवमुखबाहूरुपादकम्। मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। श्रीराघवसरोजाङ्घ्रिभृङ्गं लङ्घितसागरम्। मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। मैनाकाश्लिष्टमक्लेशं जितकद्रुं महाबलम्। मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। सिंहिकाहिंसकं शङ्कुलङ्किणी बलभञ्जकम्। मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। लङ्कासैन्याक्षफालाक्षमिन्द्रजिद्बलभञ्जकम्। मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। अशोकवनिताशोकशोषकं रामसेवकम्। मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। सत्यात्मतीर्थशिष्येण वादिराजेन निर्मितम्। हनूमदष्टकं नित्यं पठेद्यः सिद्धिमाप्नुयात्। जाम्बवत्पूज्यपादाब्जं वरुणाशाविराजितम्। हनूमन्तं सदा वन्दे रामसेवकमादरात्। इति श्रीमखस्थलहनूमदष्टकम्। अथ श्रीपश्चिमाभिमुख मखस्थलहनूमदष्टकम्। विद्याबलसमायुक्तमञ्जनावायुनन्दनम्। मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। रविरक्षापरं भावि परमेष्ठिनमव्ययम्। मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। सुग्रीवमित्रं सुग्रीवमुखबाहूरुपादकम्। मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। श्रीराघवसरोजाङ्घ्रिभृङ्गं लङ्घितसागरम्। मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। मैनाकाश्लिष्टमक्लेशं जितकद्रुं महाबलम्। मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। सिंहिकाहिंसकं शङ्कुलङ्किणी बलभञ्जकम्। मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। लङ्कासैन्याक्षफालाक्षमिन्द्रजिद्बलभञ्जकम्। मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। अशोकवनिताशोकशोषकं रामसेवकम्। मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। सत्यात्मतीर्थशिष्येण वादिराजेन निर्मितम्। हनूमदष्टकं नित्यं पठेद्यः सिद्धिमाप्नुयात्। जाम्बवत्पूज्यपादाब्जं वरुणाशाविराजितम्। हनूमन्तं सदा वन्दे रामसेवकमादरात्। इति श्रीमखस्थलहनूमदष्टकम्। अथ श्रीपश्चिमाभिमुख मखस्थलहनूमदष्टकम्। विद्याबलसमायुक्तमञ्जनावायुनन्दनम्। मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। रविरक्षापरं भावि परमेष्ठिनमव्ययम्। मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। सुग्रीवमित्रं सुग्रीवमुखबाहूरुपादकम्। मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। श्रीराघवसरोजाङ्घ्रिभृङ्गं लङ्घितसागरम्। मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। मैनाकाश्लिष्टमक्लेशं जितकद्रुं महाबलम्। मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। सिंहिकाहिंसकं शङ्कुलङ्किणी बलभञ्जकम्। मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। लङ्कासैन्याक्षफालाक्षमिन्द्रजिद्बलभञ्जकम् मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। अशोकवनिताशोकशोषकं रामसेवकम् मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। सत्यात्मतीर्थशिष्येण वादिराजेन निर्मितम् हनूमदष्टकं नित्यं पठेद्यः सिद्धिमाप्नुयात्। जाम्बवत्पूज्यपादाब्जं वरुणाशाविराजितम् हनूमन्तं सदा वन्दे रामसेवकमादरात्। इति श्रीमखस्थलहनूमदष्टकम्। अथ श्रीपश्चिमाभिमुख मखस्थलहनूमदष्टकम्। विद्याबलसमायुक्तमञ्जनावायुनन्दनम् मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। रविरक्षापरं भावि परमेष्ठिनमव्ययम् मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। सुग्रीवमित्रं सुग्रीवमुखबाहूरुपादकम् मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। श्रीराघवसरोजाङ्घ्रिभृङ्गं लङ्घितसागरम् मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। मैनाकाश्लिष्टमक्लेशं जितकद्रुं महाबलम् मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। सिंहिकाहिंसकं शङ्कुलङ्किणी बलभञ्जकम् मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। लङ्कासैन्याक्षफालाक्षमिन्द्रजिद्बलभञ्जकम् मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। अशोकवनिताशोकशोषकं रामसेवकम् मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। सत्यात्मतीर्थशिष्येण वादिराजेन निर्मितम् हनूमदष्टकं नित्यं पठेद्यः सिद्धिमाप्नुयात्। जाम्बवत्पूज्यपादाब्जं वरुणाशाविराजितम् हनूमन्तं सदा वन्दे रामसेवकमादरात्। इति श्रीमखस्थलहनूमदष्टकम्। अथ श्रीपश्चिमाभिमुख मखस्थलहनूमदष्टकम्। विद्याबलसमायुक्तमञ्जनावायुनन्दनम् मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। रविरक्षापरं भावि परमेष्ठिनमव्ययम् मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। सुग्रीवमित्रं सुग्रीवमुखबाहूरुपादकम् मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। श्रीराघवसरोजाङ्घ्रिभृङ्गं लङ्घितसागरम् मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। मैनाकाश्लिष्टमक्लेशं जितकद्रुं महाबलम् मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। सिंहिकाहिंसकं शङ्कुलङ्किणी बलभञ्जकम् मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। लङ्कासैन्याक्षफालाक्षमिन्द्रजिद्बलभञ्जकम् मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। अशोकवनिताशोकशोषकं रामसेवकम् मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। सत्यात्मतीर्थशिष्येण वादिराजेन निर्मितम् हनूमदष्टकं नित्यं पठेद्यः सिद्धिमाप्नुयात्। जाम्बवत्पूज्यपादाब्जं वरुणाशा विराजितम्। हनूमन्तं सदा वन्दे रामसेवकमादरात्। इति श्रीमखस्थलहनूमदष्टकम्। अथ श्रीपश्चिमाभिमुख मखस्थलहनूमदष्टकम्। विद्याबलसमायुक्तमञ्जना वायुनन्दनम् मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। रविरक्षापरं भावि परमेष्ठिनमव्ययम् मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। सुग्रीवमित्रं सुग्रीवमुखबाहूरुपादकम् मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। श्रीराघवसरोजाङ्घ्रिभृङ्गं लङ्घितसागरम् मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। मैनाकाश्लिष्टमक्लेशं जितकद्रुं महाबलम् मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। सिंहिकाहिंसकं शङ्कुलङ्किणी बलभञ्जकम् मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। लङ्कासैन्याक्षफालाक्षमिन्द्रजिद्बलभञ्जकम् मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। अशोकवनिताशोकशोषकं रामसेवकम् मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। सत्यात्मतीर्थशिष्येण वादिराजेन निर्मितम् हनूमदष्टकं नित्यं पठेद्यः सिद्धिमाप्नुयात्। जाम्बवत्पूज्यपादाब्जं वरुणाशा विराजितम् हनूमन्तं सदा वन्दे रामसेवकमादरात्। इति श्रीमखस्थलहनूमदष्टकम्। अथ श्रीपश्चिमाभिमुख मखस्थलहनूमदष्टकम्। विद्याबलसमायुक्तमञ्जना वायुनन्दनम् मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। रविरक्षापरं भावि परमेष्ठिनमव्ययम् मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। सुग्रीवमित्रं सुग्रीवमुखबाहूरुपादकम् मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। श्रीराघवसरोजाङ्घ्रिभृङ्गं लङ्घितसागरम् मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। मैनाकाश्लिष्टमक्लेशं जितकद्रुं महाबलम् मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। सिंहिकाहिंसकं शङ्कुलङ्किणी बलभञ्जकम् मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। लङ्कासैन्याक्षफालाक्षमिन्द्रजिद्बलभञ्जकम् मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। अशोकवनिताशोकशोषकं रामसेवकम् मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। सत्यात्मतीर्थशिष्येण वादिराजेन निर्मितम् हनूमदष्टकं नित्यं पठेद्यः सिद्धिमाप्नुयात्। जाम्बवत्पूज्यपादाब्जं वरुणाशा विराजितम् हनूमन्तं सदा वन्दे रामसेवकमादरात्। इति श्रीमखस्थलहनूमदष्टकम्। अथ श्रीपश्चिमाभिमुख मखस्थलहनूमदष्टकम्। विद्याबलसमायुक्तमञ्जना वायुनन्दनम् मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। रविरक्षापरं भावि परमेष्ठिनमव्ययम्। मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। सुग्रीवमित्रं सुग्रीवमुखबाहूरुपादकम् मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। श्रीराघवसरोजाङ्घ्रिभृङ्गं लङ्घितसागरम् मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। मैनाकाश्लिष्टमक्लेशं जितकद्रुं महाबलम् मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। सिंहिकाहिंसकं शङ्कुलङ्किणी बलभञ्जकम् मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। लङ्कासैन्याक्षफालाक्षमिन्द्रजिद्बलभञ्जकम् मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। अशोकवनिताशोकशोषकं रामसेवकम् मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। सत्यात्मतीर्थशिष्येण वादिराजेन निर्मितम् हनूमदष्टकं नित्यं पठेद्यः सिद्धिमाप्नुयात्। जाम्बवत्पूज्यपादाब्जं वरुणाशाविराजितम् हनूमन्तं सदा वन्दे रामसेवकमादरात्। इति श्रीमखस्थलहनूमदष्टकम्। अथ श्रीपश्चिमाभिमुख मखस्थलहनूमदष्टकम्। विद्याबलसमायुक्तमञ्जनावायुनन्दनम् मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। रविरक्षापरं भावि परमेष्ठिनमव्ययम् मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। सुग्रीवमित्रं सुग्रीवमुखबाहूरुपादकम् मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। श्रीराघवसरोजाङ्घ्रिभृङ्गं लङ्घितसागरम् मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। मैनाकाश्लिष्टमक्लेशं जितकद्रुं महाबलम् मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। सिंहिकाहिंसकं शङ्कुलङ्किणी बलभञ्जकम् मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। लङ्कासैन्याक्षफालाक्षमिन्द्रजिद्बलभञ्जकम् मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। अशोकवनिताशोकशोषकं रामसेवकम् मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। सत्यात्मतीर्थशिष्येण वादिराजेन निर्मितम् हनूमदष्टकं नित्यं पठेद्यः सिद्धिमाप्नुयात्। जाम्बवत्पूज्यपादाब्जं वरुणाशाविराजितम् हनूमन्तं सदा वन्दे रामसेवकमादरात्। इति श्रीमखस्थलहनूमदष्टकम्। अथ श्रीपश्चिमाभिमुख मखस्थलहनूमदष्टकम्। विद्याबलसमायुक्तमञ्जनावायुनन्दनम् मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। रविरक्षापरं भावि परमेष्ठिनमव्ययम् मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। सुग्रीवमित्रं सुग्रीवमुखबाहूरुपादकम् मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। श्रीराघवसरोजाङ्घ्रिभृङ्गं लङ्घितसागरम् मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। मैनाकाश्लिष्टमक्लेशं जितकद्रुं महाबलम् मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। सिंहिका हिंसकं शङ्कुलङ्किणी बलभञ्जकम् मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। लङ्कासैन्याक्षफालाक्षमिन्द्रजिद्बलभञ्जकम् मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। अशोकवनिताशोकशोषकं रामसेवकम् मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। सत्यात्मतीर्थशिष्येण वादिराजेन निर्मितम् हनूमदष्टकं नित्यं पठेद्यः सिद्धिमाप्नुयात्। जाम्बवत्पूज्यपादाब्जं वरुणाशाविराजितम् हनूमन्तं सदा वन्दे रामसेवकमादरात्। इति श्रीमखस्थलहनूमदष्टकम्। अथ श्रीपश्चिमाभिमुख मखस्थलहनूमदष्टकम्। विद्याबलसमायुक्तमञ्जनावायुनन्दनम् मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। रविरक्षापरं भावि परमेष्ठिनमव्ययम् मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। सुग्रीवमित्रं सुग्रीवमुखबाहूरुपादकम् मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। श्रीराघवसरोजाङ्घ्रिभृङ्गं लङ्घितसागरम् मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। मैनाकाश्लिष्टमक्लेशं जितकद्रुं महाबलम् मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। सिंहिका हिंसकं शङ्कुलङ्किणी बलभञ्जकम् मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। लङ्कासैन्याक्षफालाक्षमिन्द्रजिद्बलभञ्जकम् मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। अशोकवनिताशोकशोषकं रामसेवकम् मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। सत्यात्मतीर्थशिष्येण वादिराजेन निर्मितम् हनूमदष्टकं नित्यं पठेद्यः सिद्धिमाप्नुयात्। जाम्बवत्पूज्यपादाब्जं वरुणाशाविराजितम् हनूमन्तं सदा वन्दे रामसेवकमादरात्। इति श्रीमखस्थलहनूमदष्टकम्। अथ श्रीपश्चिमाभिमुख मखस्थलहनूमदष्टकम्। विद्याबलसमायुक्तमञ्जनावायुनन्दनम् मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। रविरक्षापरं भावि परमेष्ठिनमव्ययम् मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। सुग्रीवमित्रं सुग्रीवमुखबाहूरुपादकम् मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। श्रीराघवसरोजाङ्घ्रिभृङ्गं लङ्घितसागरम् मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। मैनाकाश्लिष्टमक्लेशं जितकद्रुं महाबलम् मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। सिंहिका हिंसकं शङ्कुलङ्किणी बलभञ्जकम् मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। लङ्कासैन्याक्षफालाक्षमिन्द्रजिद्बलभञ्जकम् मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। अशोकवनिताशोकशोषकं रामसेवकम् मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। सत्यात्मतीर्थशिष्येण वादिराजेन निर्मितम्। हनूमदष्टकं नित्यं पठेद्यः सिद्धिमाप्नुयात्। जाम्बवत्पूज्यपादाब्जं वरुणाशा विराजितम्। हनूमन्तं सदा वन्दे रामसेवकमादरात्। इति श्रीमखस्थलहनूमदष्टकम्। अथ श्रीपश्चिमाभिमुख मखस्थलहनूमदष्टकम्। विद्याबलसमायुक्तमञ्जना वायुनन्दनम् मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। रविरक्षापरं भावि परमेष्ठिनमव्ययम् मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। सुग्रीवमित्रं सुग्रीवमुखबाहूरुपादकम् मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। श्रीराघवसरोजाङ्घ्रिभृङ्गं लङ्घितसागरम् मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। मैनाकाश्लिष्टमक्लेशं जितकद्रुं महाबलम् मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। सिंहिकाहिंसकं शङ्कुलङ्किणी बलभञ्जकम् मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। लङ्कासैन्याक्षफालाक्षमिन्द्रजिद्बलभञ्जकम् मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। अशोकवनिताशोकशोषकं रामसेवकम् मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। सत्यात्मतीर्थशिष्येण वादिराजेन निर्मितम् हनूमदष्टकं नित्यं पठेद्यः सिद्धिमाप्नुयात्। जाम्बवत्पूज्यपादाब्जं वरुणाशा विराजितम् हनूमन्तं सदा वन्दे रामसेवकमादरात्। इति श्रीमखस्थलहनूमदष्टकम्। अथ श्रीपश्चिमाभिमुख मखस्थलहनूमदष्टकम्। विद्याबलसमायुक्तमञ्जना वायुनन्दनम् मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। रविरक्षापरं भावि परमेष्ठिनमव्ययम् मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। सुग्रीवमित्रं सुग्रीवमुखबाहूरुपादकम् मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। श्रीराघवसरोजाङ्घ्रिभृङ्गं लङ्घितसागरम् मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। मैनाकाश्लिष्टमक्लेशं जितकद्रुं महाबलम् मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। सिंहिकाहिंसकं शङ्कुलङ्किणी बलभञ्जकम् मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। लङ्कासैन्याक्षफालाक्षमिन्द्रजिद्बलभञ्जकम् मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। अशोकवनिताशोकशोषकं रामसेवकम् मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। सत्यात्मतीर्थशिष्येण वादिराजेन निर्मितम् हनूमदष्टकं नित्यं पठेद्यः सिद्धिमाप्नुयात्। जाम्बवत्पूज्यपादाब्जं वरुणाशा विराजितम् हनूमन्तं सदा वन्दे रामसेवकमादरात्। इति श्रीमखस्थलहनूमदष्टकम्। अथ श्रीपश्चिमाभिमुख मखस्थलहनूमदष्टकम्। विद्याबलसमायुक्तमञ्जना वायुनन्दनम् मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। रविरक्षापरं भावि परमेष्ठिनमव्ययम्। मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। सुग्रीवमित्रं सुग्रीवमुखबाहूरुपादकम्। मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। श्रीराघवसरोजाङ्घ्रिभृङ्गं लङ्घितसागरम्। मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। मैनाकाश्लिष्टमक्लेशं जितकद्रुं महाबलम्। मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। सिंहिकाहिंसकं शङ्कुलङ्किणी बलभञ्जकम्। मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। लङ्कासैन्याक्षफालाक्षमिन्द्रजिद्बलभञ्जकम्। मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। अशोकवनिताशोकशोषकं रामसेवकम्। मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। सत्यात्मतीर्थशिष्येण वादिराजेन निर्मितम्। हनूमदष्टकं नित्यं पठेद्यः सिद्धिमाप्नुयात्। जाम्बवत्पूज्यपादाब्जं वरुणाशाविराजितम्। हनूमन्तं सदा वन्दे रामसेवकमादरात्। इति श्रीमखस्थलहनूमदष्टकम्। अथ श्रीपश्चिमाभिमुख मखस्थलहनूमदष्टकम्। विद्याबलसमायुक्तमञ्जनावायुनन्दनम्। मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। रविरक्षापरं भावि परमेष्ठिनमव्ययम्। मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। सुग्रीवमित्रं सुग्रीवमुखबाहूरुपादकम्। मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। श्रीराघवसरोजाङ्घ्रिभृङ्गं लङ्घितसागरम्। मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। मैनाकाश्लिष्टमक्लेशं जितकद्रुं महाबलम्। मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। सिंहिकाहिंसकं शङ्कुलङ्किणी बलभञ्जकम्। मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। लङ्कासैन्याक्षफालाक्षमिन्द्रजिद्बलभञ्जकम्। मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। अशोकवनिताशोकशोषकं रामसेवकम्। मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। सत्यात्मतीर्थशिष्येण वादिराजेन निर्मितम्। हनूमदष्टकं नित्यं पठेद्यः सिद्धिमाप्नुयात्। जाम्बवत्पूज्यपादाब्जं वरुणाशाविराजितम्। हनूमन्तं सदा वन्दे रामसेवकमादरात्। इति श्रीमखस्थलहनूमदष्टकम्। अथ श्रीपश्चिमाभिमुख मखस्थलहनूमदष्टकम्। विद्याबलसमायुक्तमञ्जनावायुनन्दनम्। मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। रविरक्षापरं भावि परमेष्ठिनमव्ययम्। मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। सुग्रीवमित्रं सुग्रीवमुखबाहूरुपादकम्। मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। श्रीराघवसरोजाङ्घ्रिभृङ्गं लङ्घितसागरम्। मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। मैनाकाश्लिष्टमक्लेशं जितकद्रुं महाबलम्। मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। सिंहिकाहिंसकं शङ्कुलङ्किणी बलभञ्जकम् मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। लङ्कासैन्याक्षफालाक्षमिन्द्रजिद्बलभञ्जकम् मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। अशोकवनिताशोकशोषकं रामसेवकम् मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। सत्यात्मतीर्थशिष्येण वादिराजेन निर्मितम् हनूमदष्टकं नित्यं पठेद्यः सिद्धिमाप्नुयात्। जाम्बवत्पूज्यपादाब्जं वरुणाशाविराजितम् हनूमन्तं सदा वन्दे रामसेवकमादरात्। इति श्रीमखस्थलहनूमदष्टकम्। अथ श्रीपश्चिमाभिमुख मखस्थलहनूमदष्टकम्। विद्याबलसमायुक्तमञ्जनावायुनन्दनम् मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। रविरक्षापरं भावि परमेष्ठिनमव्ययम् मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। सुग्रीवमित्रं सुग्रीवमुखबाहूरुपादकम् मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। श्रीराघवसरोजाङ्घ्रिभृङ्गं लङ्घितसागरम् मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। मैनाकाश्लिष्टमक्लेशं जितकद्रुं महाबलम् मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। सिंहिकाहिंसकं शङ्कुलङ्किणी बलभञ्जकम् मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। लङ्कासैन्याक्षफालाक्षमिन्द्रजिद्बलभञ्जकम् मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। अशोकवनिताशोकशोषकं रामसेवकम् मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। सत्यात्मतीर्थशिष्येण वादिराजेन निर्मितम् हनूमदष्टकं नित्यं पठेद्यः सिद्धिमाप्नुयात्। जाम्बवत्पूज्यपादाब्जं वरुणाशाविराजितम् हनूमन्तं सदा वन्दे रामसेवकमादरात्। इति श्रीमखस्थलहनूमदष्टकम्। अथ श्रीपश्चिमाभिमुख मखस्थलहनूमदष्टकम्। विद्याबलसमायुक्तमञ्जनावायुनन्दनम् मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। रविरक्षापरं भावि परमेष्ठिनमव्ययम् मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। सुग्रीवमित्रं सुग्रीवमुखबाहूरुपादकम् मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। श्रीराघवसरोजाङ्घ्रिभृङ्गं लङ्घितसागरम् मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। मैनाकाश्लिष्टमक्लेशं जितकद्रुं महाबलम् मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। सिंहिकाहिंसकं शङ्कुलङ्किणी बलभञ्जकम् मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। लङ्कासैन्याक्षफालाक्षमिन्द्रजिद्बलभञ्जकम् मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। अशोकवनिताशोकशोषकं रामसेवकम् मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। सत्यात्मतीर्थशिष्येण वादिराजेन निर्मितम्। हनूमदष्टकं नित्यं पठेद्यः सिद्धिमाप्नुयात्। जाम्बवत्पूज्यपादाब्जं वरुणाशा विराजितम्। हनूमन्तं सदा वन्दे रामसेवकमादरात्। इति श्रीमखस्थलहनूमदष्टकम्। अथ श्रीपश्चिमाभिमुख मखस्थलहनूमदष्टकम्। विद्याबलसमायुक्तमञ्जना वायुनन्दनम्। मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। रविरक्षापरं भावि परमेष्ठिनमव्ययम्। मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। सुग्रीवमित्रं सुग्रीवमुखबाहूरुपादकम्। मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। श्रीराघवसरोजाङ्घ्रिभृङ्गं लङ्घितसागरम्। मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। मैनाकाश्लिष्टमक्लेशं जितकद्रुं महाबलम्। मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। सिंहिकाहिंसकं शङ्कुलङ्किणी बलभञ्जकम्। मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। लङ्कासैन्याक्षफालाक्षमिन्द्रजिद्बलभञ्जकम्। मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। अशोकवनिताशोकशोषकं रामसेवकम्। मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। सत्यात्मतीर्थशिष्येण वादिराजेन निर्मितम्। हनूमदष्टकं नित्यं पठेद्यः सिद्धिमाप्नुयात्। जाम्बवत्पूज्यपादाब्जं वरुणाशा विराजितम्। हनूमन्तं सदा वन्दे रामसेवकमादरात्। इति श्रीमखस्थलहनूमदष्टकम्। अथ श्रीपश्चिमाभिमुख मखस्थलहनूमदष्टकम्। विद्याबलसमायुक्तमञ्जना वायुनन्दनम्। मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। रविरक्षापरं भावि परमेष्ठिनमव्ययम्। मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। सुग्रीवमित्रं सुग्रीवमुखबाहूरुपादकम्। मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। श्रीराघवसरोजाङ्घ्रिभृङ्गं लङ्घितसागरम्। मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। मैनाकाश्लिष्टमक्लेशं जितकद्रुं महाबलम्। मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। सिंहिकाहिंसकं शङ्कुलङ्किणी बलभञ्जकम्। मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। लङ्कासैन्याक्षफालाक्षमिन्द्रजिद्बलभञ्जकम्। मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। अशोकवनिताशोकशोषकं रामसेवकम्। मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। सत्यात्मतीर्थशिष्येण वादिराजेन निर्मितम्। हनूमदष्टकं नित्यं पठेद्यः सिद्धिमाप्नुयात्। जाम्बवत्पूज्यपादाब्जं वरुणाशा विराजितम्। हनूमन्तं सदा वन्दे रामसेवकमादरात्। इति श्रीमखस्थलहनूमदष्टकम्। अथ श्रीपश्चिमाभिमुख मखस्थलहनूमदष्टकम्। विद्याबलसमायुक्तमञ्जना वायुनन्दनम्। मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। रविरक्षापरं भावि परमेष्ठिनमव्ययम्। मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। सुग्रीवमित्रं सुग्रीवमुखबाहूरुपादकम्। मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। श्रीराघवसरोजाङ्घ्रिभृङ्गं लङ्घितसागरम्। मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। मैनाकाश्लिष्टमक्लेशं जितकद्रुं महाबलम्। मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। सिंहिकाहिंसकं शङ्कुलङ्किणी बलभञ्जकम्। मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। लङ्कासैन्याक्षफालाक्षमिन्द्रजिद्बलभञ्जकम्। मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। अशोकवनिताशोकशोषकं रामसेवकम्। मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। सत्यात्मतीर्थशिष्येण वादिराजेन निर्मितम्। हनूमदष्टकं नित्यं पठेद्यः सिद्धिमाप्नुयात्। जाम्बवत्पूज्यपादाब्जं वरुणाशाविराजितम्। हनूमन्तं सदा वन्दे रामसेवकमादरात्। इति श्रीमखस्थलहनूमदष्टकम्। अथ श्रीपश्चिमाभिमुख मखस्थलहनूमदष्टकम्। विद्याबलसमायुक्तमञ्जना वायुनन्दनम्। मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। रविरक्षापरं भावि परमेष्ठिनमव्ययम्। मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। सुग्रीवमित्रं सुग्रीवमुखबाहूरुपादकम्। मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। श्रीराघवसरोजाङ्घ्रिभृङ्गं लङ्घितसागरम्। मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। मैनाकाश्लिष्टमक्लेशं जितकद्रुं महाबलम्। मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। सिंहिकाहिंसकं शङ्कुलङ्किणी बलभञ्जकम्। मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। लङ्कासैन्याक्षफालाक्षमिन्द्रजिद्बलभञ्जकम्। मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। अशोकवनिताशोकशोषकं रामसेवकम्। मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। सत्यात्मतीर्थशिष्येण वादिराजेन निर्मितम्। हनूमदष्टकं नित्यं पठेद्यः सिद्धिमाप्नुयात्। जाम्बवत्पूज्यपादाब्जं वरुणाशाविराजितम्। हनूमन्तं सदा वन्दे रामसेवकमादरात्। इति श्रीमखस्थलहनूमदष्टकम्। अथ श्रीपश्चिमाभिमुख मखस्थलहनूमदष्टकम्। विद्याबलसमायुक्तमञ्जना वायुनन्दनम्। मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। रविरक्षापरं भावि परमेष्ठिनमव्ययम्। मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। सुग्रीवमित्रं सुग्रीवमुखबाहूरुपादकम्। मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। श्रीराघवसरोजाङ्घ्रिभृङ्गं लङ्घितसागरम्। मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। मैनाकाश्लिष्टमक्लेशं जितकद्रुं महाबलम्। मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। सिंहिकाहिंसकं शङ्कुलङ्किणी बलभञ्जकम्। मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। लङ्कासैन्याक्षफालाक्षमिन्द्रजिद्बलभञ्जकम्। मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। अशोकवनिताशोकशोषकं रामसेवकम्। मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। सत्यात्मतीर्थशिष्येण वादिराजेन निर्मितम्। हनूमदष्टकं नित्यं पठेद्यः सिद्धिमाप्नुयात्। जाम्बवत्पूज्यपादाब्जं वरुणाशाविराजितम्। हनूमन्तं सदा वन्दे रामसेवकमादरात्। इति श्रीमखस्थलहनूमदष्टकम्। अथ श्रीपश्चिमाभिमुख मखस्थलहनूमदष्टकम्। विद्याबलसमायुक्तमञ्जनावायुनन्दनम्। मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। रविरक्षापरं भावि परमेष्ठिनमव्ययम्। मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। सुग्रीवमित्रं सुग्रीवमुखबाहूरुपादकम्। मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। श्रीराघवसरोजाङ्घ्रिभृङ्गं लङ्घितसागरम्। मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। मैनाकाश्लिष्टमक्लेशं जितकद्रुं महाबलम्। मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। सिंहिकाहिंसकं शङ्कुलङ्किणी बलभञ्जकम्। मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। लङ्कासैन्याक्षफालाक्षमिन्द्रजिद्बलभञ्जकम्। मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। अशोकवनिताशोकशोषकं रामसेवकम्। मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। सत्यात्मतीर्थशिष्येण वादिराजेन निर्मितम्। हनूमदष्टकं नित्यं पठेद्यः सिद्धिमाप्नुयात्। जाम्बवत्पूज्यपादाब्जं वरुणाशाविराजितम्। हनूमन्तं सदा वन्दे रामसेवकमादरात्। इति श्रीमखस्थलहनूमदष्टकम्। अथ श्रीपश्चिमाभिमुख मखस्थलहनूमदष्टकम्। विद्याबलसमायुक्तमञ्जनावायुनन्दनम्। मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। रविरक्षापरं भावि परमेष्ठिनमव्ययम्। मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। सुग्रीवमित्रं सुग्रीवमुखबाहूरुपादकम्। मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। श्रीराघवसरोजाङ्घ्रिभृङ्गं लङ्घितसागरम्। मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। मैनाकाश्लिष्टमक्लेशं जितकद्रुं महाबलम्। मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। सिंहिकाहिंसकं शङ्कुलङ्किणी बलभञ्जकम्। मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। लङ्कासैन्याक्षफालाक्षमिन्द्रजिद्बलभञ्जकम्। मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। अशोकवनिताशोकशोषकं रामसेवकम्। मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। सत्यात्मतीर्थशिष्येण वादिराजेन निर्मितम् हनूमदष्टकं नित्यं पठेद्यः सिद्धिमाप्नुयात्। जाम्बवत्पूज्यपादाब्जं वरुणाशाविराजितम् हनूमन्तं सदा वन्दे रामसेवकमादरात्। इति श्रीमखस्थलहनूमदष्टकम्। अथ श्रीपश्चिमाभिमुख मखस्थलहनूमदष्टकम्। विद्याबलसमायुक्तमञ्जना वायुनन्दनम् मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। रविरक्षापरं भावि परमेष्ठिनमव्ययम् मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। सुग्रीवमित्रं सुग्रीवमुखबाहूरुपादकम् मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। श्रीराघवसरोजाङ्घ्रिभृङ्गं लङ्घितसागरम् मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। मैनाकाश्लिष्टमक्लेशं जितकद्रुं महाबलम् मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। सिंहिकाहिंसकं शङ्कुलङ्किणी बलभञ्जकम् मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। लङ्कासैन्याक्षफालाक्षमिन्द्रजिद्बलभञ्जकम् मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। अशोकवनिताशोकशोषकं रामसेवकम् मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। सत्यात्मतीर्थशिष्येण वादिराजेन निर्मितम् हनूमदष्टकं नित्यं पठेद्यः सिद्धिमाप्नुयात्। जाम्बवत्पूज्यपादाब्जं वरुणाशाविराजितम् हनूमन्तं सदा वन्दे रामसेवकमादरात्। इति श्रीमखस्थलहनूमदष्टकम्। अथ श्रीपश्चिमाभिमुख मखस्थलहनूमदष्टकम्। विद्याबलसमायुक्तमञ्जना वायुनन्दनम् मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। रविरक्षापरं भावि परमेष्ठिनमव्ययम् मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। सुग्रीवमित्रं सुग्रीवमुखबाहूरुपादकम् मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। श्रीराघवसरोजाङ्घ्रिभृङ्गं लङ्घितसागरम् मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। मैनाकाश्लिष्टमक्लेशं जितकद्रुं महाबलम् मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। सिंहिकाहिंसकं शङ्कुलङ्किणी बलभञ्जकम् मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। लङ्कासैन्याक्षफालाक्षमिन्द्रजिद्बलभञ्जकम् मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। अशोकवनिताशोकशोषकं रामसेवकम् मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। सत्यात्मतीर्थशिष्येण वादिराजेन निर्मितम् हनूमदष्टकं नित्यं पठेद्यः सिद्धिमाप्नुयात्। जाम्बवत्पूज्यपादाब्जं वरुणाशाविराजितम् हनूमन्तं सदा वन्दे रामसेवकमादरात्। इति श्रीमखस्थलहनूमदष्टकम्। अथ श्रीपश्चिमाभिमुख मखस्थलहनूमदष्टकम्। विद्याबलसमायुक्तमञ्जना वायुनन्दनम् मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। रविरक्षापरं भावि परमेष्ठिनमव्ययम् मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। सुग्रीवमित्रं सुग्रीवमुखबाहूरुपादकम् मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। श्रीराघवसरोजाङ्घ्रिभृङ्गं लङ्घितसागरम् मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। मैनाकाश्लिष्टमक्लेशं जितकद्रुं महाबलम् मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। सिंहिकाहिंसकं शङ्कुलङ्किणी बलभञ्जकम् मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। लङ्कासैन्याक्षफालाक्षमिन्द्रजिद्बलभञ्जकम् मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। अशोकवनिताशोकशोषकं रामसेवकम् मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। सत्यात्मतीर्थशिष्येण वादिराजेन निर्मितम् हनूमदष्टकं नित्यं पठेद्यः सिद्धिमाप्नुयात्। जाम्बवत्पूज्यपादाब्जं वरुणाशाविराजितम् हनूमन्तं सदा वन्दे रामसेवकमादरात्। इति श्रीमखस्थलहनूमदष्टकम्। अथ श्रीपश्चिमाभिमुख मखस्थलहनूमदष्टकम्। विद्याबलसमायुक्तमञ्जना वायुनन्दनम् मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। रविरक्षापरं भावि परमेष्ठिनमव्ययम् मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। सुग्रीवमित्रं सुग्रीवमुखबाहूरुपादकम् मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। श्रीराघवसरोजाङ्घ्रिभृङ्गं लङ्घितसागरम् मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। मैनाकाश्लिष्टमक्लेशं जितकद्रुं महाबलम् मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। सिंहिकाहिंसकं शङ्कुलङ्किणी बलभञ्जकम् मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। लङ्कासैन्याक्षफालाक्षमिन्द्रजिद्बलभञ्जकम् मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। अशोकवनिताशोकशोषकं रामसेवकम् मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। सत्यात्मतीर्थशिष्येण वादिराजेन निर्मितम् हनूमदष्टकं नित्यं पठेद्यः सिद्धिमाप्नुयात्। जाम्बवत्पूज्यपादाब्जं वरुणाशाविराजितम् हनूमन्तं सदा वन्दे रामसेवकमादरात्। इति श्रीमखस्थलहनूमदष्टकम्। अथ श्रीपश्चिमाभिमुख मखस्थलहनूमदष्टकम्। विद्याबलसमायुक्तमञ्जना वायुनन्दनम् मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। रविरक्षापरं भावि परमेष्ठिनमव्ययम् मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। सुग्रीवमित्रं सुग्रीवमुखबाहूरुपादकम् मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। श्रीराघवसरोजाङ्घ्रिभृङ्गं लङ्घितसागरम्। मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। मैनाकाश्लिष्टमक्लेशं जितकद्रुं महाबलम्। मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। सिंहिकाहिंसकं शङ्कुलङ्किणी बलभञ्जकम्। मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। लङ्कासैन्याक्षफालाक्षमिन्द्रजिद्बलभञ्जकम्। मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। अशोकवनिताशोकशोषकं रामसेवकम्। मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। सत्यात्मतीर्थशिष्येण वादिराजेन निर्मितम्। हनूमदष्टकं नित्यं पठेद्यः सिद्धिमाप्नुयात्। जाम्बवत्पूज्यपादाब्जं वरुणाशाविराजितम्। हनूमन्तं सदा वन्दे रामसेवकमादरात्। इति श्रीमखस्थलहनूमदष्टकम्। अथ श्रीपश्चिमाभिमुख मखस्थलहनूमदष्टकम्। विद्याबलसमायुक्तमञ्जना वायुनन्दनम्। मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। रविरक्षापरं भावि परमेष्ठिनमव्ययम्। मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। सुग्रीवमित्रं सुग्रीवमुखबाहूरुपादकम्। मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। श्रीराघवसरोजाङ्घ्रिभृङ्गं लङ्घितसागरम्। मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। मैनाकाश्लिष्टमक्लेशं जितकद्रुं महाबलम्। मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। सिंहिकाहिंसकं शङ्कुलङ्किणी बलभञ्जकम्। मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। लङ्कासैन्याक्षफालाक्षमिन्द्रजिद्बलभञ्जकम्। मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। अशोकवनिताशोकशोषकं रामसेवकम्। मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। सत्यात्मतीर्थशिष्येण वादिराजेन निर्मितम्। हनूमदष्टकं नित्यं पठेद्यः सिद्धिमाप्नुयात्। जाम्बवत्पूज्यपादाब्जं वरुणाशाविराजितम्। हनूमन्तं सदा वन्दे रामसेवकमादरात्। इति श्रीमखस्थलहनूमदष्टकम्। अथ श्रीपश्चिमाभिमुख मखस्थलहनूमदष्टकम्। विद्याबलसमायुक्तमञ्जना वायुनन्दनम्। मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। रविरक्षापरं भावि परमेष्ठिनमव्ययम्। मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। सुग्रीवमित्रं सुग्रीवमुखबाहूरुपादकम्। मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। श्रीराघवसरोजाङ्घ्रिभृङ्गं लङ्घितसागरम्। मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। मैनाकाश्लिष्टमक्लेशं जितकद्रुं महाबलम्। मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। सिंहिकाहिंसकं शङ्कुलङ्किणी बलभञ्जकम्। मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। लङ्कासैन्याक्षफालाक्षमिन्द्रजिद्बलभञ्जकम्। मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। अशोकवनिताशोकशोषकं रामसेवकम्। मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। सत्यात्मतीर्थशिष्येण वादिराजेन निर्मितम्। हनूमदष्टकं नित्यं पठेद्यः सिद्धिमाप्नुयात्। जाम्बवत्पूज्यपादाब्जं वरुणाशाविराजितम्। हनूमन्तं सदा वन्दे रामसेवकमादरात्। इति श्रीमखस्थलहनूमदष्टकम्। अथ श्रीपश्चिमाभिमुख मखस्थलहनूमदष्टकम्। विद्याबलसमायुक्तमञ्जना वायुनन्दनम्। मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। रविरक्षापरं भावि परमेष्ठिनमव्ययम्। मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। सुग्रीवमित्रं सुग्रीवमुखबाहूरुपादकम्। मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। श्रीराघवसरोजाङ्घ्रिभृङ्गं लङ्घितसागरम्। मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। मैनाकाश्लिष्टमक्लेशं जितकद्रुं महाबलम्। मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। सिंहिकाहिंसकं शङ्कुलङ्किणी बलभञ्जकम्। मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। लङ्कासैन्याक्षफालाक्षमिन्द्रजिद्बलभञ्जकम्। मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। अशोकवनिताशोकशोषकं रामसेवकम्। मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। सत्यात्मतीर्थशिष्येण वादिराजेन निर्मितम्। हनूमदष्टकं नित्यं पठेद्यः सिद्धिमाप्नुयात्। जाम्बवत्पूज्यपादाब्जं वरुणाशाविराजितम्। हनूमन्तं सदा वन्दे रामसेवकमादरात्। इति श्रीमखस्थलहनूमदष्टकम्। अथ श्रीपश्चिमाभिमुख मखस्थलहनूमदष्टकम्। विद्याबलसमायुक्तमञ्जना वायुनन्दनम्। मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। रविरक्षापरं भावि परमेष्ठिनमव्ययम्। मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। सुग्रीवमित्रं सुग्रीवमुखबाहूरुपादकम्। मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। श्रीराघवसरोजाङ्घ्रिभृङ्गं लङ्घितसागरम्। मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। मैनाकाश्लिष्टमक्लेशं जितकद्रुं महाबलम्। मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। सिंहिकाहिंसकं शङ्कुलङ्किणी बलभञ्जकम्। मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। लङ्कासैन्याक्षफालाक्षमिन्द्रजिद्बलभञ्जकम्। मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। अशोकवनिताशोकशोषकं रामसेवकम्। मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। सत्यात्मतीर्थशिष्येण वादिराजेन निर्मितम्। हनूमदष्टकं नित्यं पठेद्यः सिद्धिमाप्नुयात्। जाम्बवत्पूज्यपादाब्जं वरुणाशाविराजितम्। हनूमन्तं सदा वन्दे रामसेवकमादरात्। इति श्रीमखस्थलहनूमदष्टकम्। अथ श्रीपश्चिमाभिमुख। मखस्थलहनूमदष्टकम्। विद्याबलसमायुक्तमञ्जनावायुनन्दनम् मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। रविरक्षापरं भावि परमेष्ठिनमव्ययम् मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। सुग्रीवमित्रं सुग्रीवमुखबाहूरुपादकम् मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। श्रीराघवसरोजाङ्घ्रिभृङ्गं लङ्घितसागरम् मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। मैनाकाश्लिष्टमक्लेशं जितकद्रुं महाबलम् मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। सिंहिकाहिंसकं शङ्कुलङ्किणी बलभञ्जकम् मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। लङ्कासैन्याक्षफालाक्षमिन्द्रजिद्बलभञ्जकम् मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। अशोकवनिताशोकशोषकं रामसेवकम् मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। सत्यात्मतीर्थशिष्येण वादिराजेन निर्मितम् हनूमदष्टकं नित्यं पठेद्यः सिद्धिमाप्नुयात्। जाम्बवत्पूज्यपादाब्जं वरुणाशाविराजितम् हनूमन्तं सदा वन्दे रामसेवकमादरात्। इति श्रीमखस्थलहनूमदष्टकम्। अथ श्रीपश्चिमाभिमुख मखस्थलहनूमदष्टकम्। विद्याबलसमायुक्तमञ्जनावायुनन्दनम् मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। रविरक्षापरं भावि परमेष्ठिनमव्ययम् मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। सुग्रीवमित्रं सुग्रीवमुखबाहूरुपादकम् मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। श्रीराघवसरोजाङ्घ्रिभृङ्गं लङ्घितसागरम् मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। मैनाकाश्लिष्टमक्लेशं जितकद्रुं महाबलम् मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। सिंहिकाहिंसकं शङ्कुलङ्किणी बलभञ्जकम् मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। लङ्कासैन्याक्षफालाक्षमिन्द्रजिद्बलभञ्जकम् मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। अशोकवनिताशोकशोषकं रामसेवकम् मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। सत्यात्मतीर्थशिष्येण वादिराजेन निर्मितम् हनूमदष्टकं नित्यं पठेद्यः सिद्धिमाप्नुयात्। जाम्बवत्पूज्यपादाब्जं वरुणाशाविराजितम् हनूमन्तं सदा वन्दे रामसेवकमादरात्। इति श्रीमखस्थलहनूमदष्टकम्। अथ श्रीपश्चिमाभिमुख मखस्थलहनूमदष्टकम्। विद्याबलसमायुक्तमञ्जनावायुनन्दनम् मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। रविरक्षापरं भावि परमेष्ठिनमव्ययम् मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। सुग्रीवमित्रं सुग्रीवमुखबाहूरुपादकम् मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। श्रीराघवसरोजाङ्घ्रिभृङ्गं लङ्घितसागरम्। मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। मैनाकाश्लिष्टमक्लेशं जितकद्रुं महाबलम्। मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। सिंहिकाहिंसकं शङ्कुलङ्किणी बलभञ्जकम्। मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। लङ्कासैन्याक्षफालाक्षमिन्द्रजिद्बलभञ्जकम्। मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। अशोकवनिताशोकशोषकं रामसेवकम्। मखस्थलपुराधीशं पश्चिमाभिमुखं भजे। सत्यात्मतीर्थशिष्येण वादिराजेन निर्मितम्। हनूमदष्टकं नित्यं पठेद्यः सिद्धिमाप्नुयात्। जाम्बवत्पूज्यपादाब्जं वरुणाशाविराजितम्। हनूमन्तं सदा वन्दे रामसेवकमादरात्। इति श्रीमखस्थलहनूमदष्टकम् भारतीरमणमुख्यप्राणान्तर्गत श्रीकृष्णार्पणमस्तु।